श्रीमद्वाल्मीकिरामायणं सुन्दरकाण्डम् अष्टपञ्चाशत् सर्गः हनूमद्वृत्तानुकथनम्। ततस्तस्य गिरेशृङ्गे महेन्द्रस्य महाबलाः हनुमत्प्रमुखाः प्रीतिं हरयो जग्मुरुत्तमां। तं ततः प्रीतिसंहृष्टः प्रीतिमन्तं महाकपिं जाम्बवान् कार्यवृत्तान्तम् अपृच्छदनिलात्मजं। कथं दृष्टा त्वया देवी कथं वा तत्र वर्तते, तस्यां वास कथं वृत्तः क्रूरकर्मा दशाननः। तत्त्वतः सर्वमेतन्नः प्रब्रूहि त्वं महाकपे, सम्मार्गिता कथं देवी किं च सा प्रत्यभाषत। कृतार्थाश्चिन्तयिष्यामो भूयः कार्यविनिश्चयम्, यश्चार्थस्तत्र वक्तव्यो गतैरस्माभिरात्मवान्। रक्षितव्यं च यत्तत्र तद्भवान् व्याकरोतु नः। स नियुक्तस्ततस्तेन सम्प्रहृष्टतनूरुहः, प्रणम्य शिरसा देव्यै सीतायै प्रत्यभाषत। प्रत्यक्षमेव भवतां महेन्द्राग्रात् खमाप्लुतः, उददेर्दक्षिणं पारं काङ्क्षमाणः समाहितः। गच्छतश्च हि मे घोरं विघ्नरूपमिवाभवत्, काञ्चनं शिखरं दिव्यं पश्यामि सुमनोहरं। स्थितं पन्थानमावृत्य मेने विघ्नं च तं नगम्, उपसङ्गम्य तं दिव्यं काञ्चनं नगसत्तमं। कृता मे मनसा बुद्धिर्भेतव्योऽयं मयेति च, प्रहतं च मया तस्य लाङ्गूलेन महागिरेः। शिखरं सूर्यसङ्काशं व्यशीर्यत सहस्रधा, व्यवसायं च तं बुद्ध्वा सहोवाच महागिरिः। पुत्रेति मधुरां वाणीं मनः प्रह्लादयन्निव, पितृव्यं चापि मां विद्धि सखायं मातरिश्वनः। मैनाकमिति विख्यातं निवसन्तं महोदधौ, पक्षवन्तः पुरा पुत्र बभूवुः पर्वतोत्तमाः। चन्दतः पृथिवीं चेरुर्बाधमानाः समन्ततः, श्रुत्वा नगानां चरितं महेन्द्रः पाकशासनः। चिच्छेद भगवान् पक्षान् वज्रेणैषां सहस्रशः, अहं तु मोक्षितस्तस्मात् तव पित्रा महात्मना। मारुतेन तदा वत्स प्रक्षिप्तोऽस्मि महार्णवे, रामस्य च मया साह्ये वर्तितव्यमरिन्दम। रामो धर्मभृतां श्रेष्ठो महेन्द्रसमविक्रमः, एतत् श्रुत्वा वचस्तस्य मैनाकस्य महात्मनः। कार्यमावेद्य तु गिरेर्उद्यतं च मनो मम, तेन चाहमनुज्ञातो मैनाकेन महात्मना। स चाप्यन्तर्हितः शैलो मानुषेण वपुष्मता, शरीरेण महाशैलः शैलेन च महोदधौ। उत्तमं जवमास्थाय शेषं पन्थानमास्थितः, ततोऽहं सुचिरं कालं वेगेनाभ्यगमं पथि। ततः पश्याम्यहं देवीं सुरसां नागमातरं, समुद्रमध्ये सा देवी वचनं मामभाषत। मम भक्षः प्रदिष्टस्त्वम् अमरैर्हरिसत्तम, अतस्त्वां भक्षयिष्यामि विहितस्त्वं चिरस्य मे। एवमुक्तः सुरसया प्राञ्जलिः प्रणतस्थितः, विवर्णवदनो भूत्वा वाक्यं चेदमुदीरयन्। रामो दाशरथिः श्रीमान् प्रविष्टो दण्डकावनं, लक्ष्मणेन सह भ्रात्रा सीतया च परन्तपः। तस्य सीता हृता भार्या रावणेन दुरात्मना, तस्याः सकाशं दूतोऽहं गमिष्ये रामशासनात्। कर्तुमर्हसि रामस्य साहाय्यं विषये सति, अथवा मैथिलीं दृष्ट्वा रामं चाक्लिष्टकारिणम्। आगमिष्यामि ते वक्त्रं सत्यं प्रतिशृणोमि ते। एवमुक्ता मया सा तु सुरसा कामरूपिणी, अब्रवीन्नातिवर्तेत कश्चिदेशवरो मम। एवमुक्तः सुरसया दशयोजनमायतः, ततोऽर्धगुणविस्तारो बभूवाहं क्षणेन तु। मत्प्रमाणाधिकं चैव व्यादितं तु मुखं तया, तद्दृष्ट्वा व्यादितं चास्यं ह्रस्वं ह्यकरवं वपुः। तस्मिन् मुहूर्ते च पुनर्बभूवाङ्गुष्ठमात्रकः, अभिपत्याशु तद्वक्त्रं निर्गतोऽहं ततः क्षणात्। अब्रवीत्सुरसा देवी स्वेन रूपेण मां पुनः,
अर्थसिद्ध्यै हरिश्रेष्ठ गच्छ सौम्य यथा सुखं समानय च वैदेहीं राघवेण महात्मना सुखी भव महाबाहो प्रीतास्मि तव वानर ततोऽहं साधु साध्वीति सर्वभूतैः प्रशंसितः ततोऽन्तरिक्षं विपुलं प्लुतोऽहं गरुडो यथा छाया मे निगृहीता च न च पश्यामि किञ्चन सोऽहं विगतवेगस्तु दिशो दश विलोकयन् न किञ्चित् तत्र पश्यामि येन मेऽपहृता गतिः ततो मे बुद्धिरुत्पन्ना किं नाम गमने मम ईदृशो विघ्न उत्पन्नो रूपं यत्र न दृश्यते अधोभागेन मे दृष्टिः शोचता पातिता मया ततोद्राक्षमहं भीमां राक्षसीं सलिलेशयां प्रहस्य च महानादमुक्तोऽहं भीमया तया अवस्थितमसम्भ्रान्तम् इदं वाक्यमशोभनं क्वासि गन्ता महाकाय क्षुधिताया ममेप्सितः भक्षः प्रीणय मे देहं चिरमाहारवर्जितं बाढमित्येव तां वाणीं प्रत्यगृह्णामहं ततः आस्य प्रमाणादधिकं तस्याः कायमपूरयं तस्याश्चास्यं महद्भीमं वर्धते मम भक्षणे न च मां सा तु बुबुधे मम वा निकृतं कृतं ततोऽहं विपुलं रूपं संक्षिप्य निमिषान्तरात् तस्या हृदयमादाय प्रपतामि नभस्थलं सा विसृष्टभुजा भीमा पपातलवणाम्भसि मया पर्वतसङ्काशा निकृत्तहृदया सती शृणोमि खगतानां च सिद्धानां चारणैः सह राक्षसी सिंहिका भीमा क्षिप्रं हनुमता हता तां हत्वा पुनरेवाहं कृत्यमात्यैकं स्मरन् गत्वा चाहं महाध्वानं पश्यामि नगमण्डितं दक्षिणं तीरमुदधेर्लङ्का यत्र च सा पुरी अस्तं दिनकरे याते रक्षसां निलयं पुरं प्रविष्टोऽहमविज्ञातो रक्षोभिर्भीमविक्रमैः तत्र प्रविशतश्चापि कल्पान्तघनसन्निभा अट्टहासं विमुञ्चन्ती नारी काप्युत्थिता पुरः जिघांसन्तीं ततस्तां तु ज्वलदग्निशिरोरुहां सव्यमुष्टिप्रहारेण पराजित्य सुभैरवां प्रदोषकाले प्रविशं भीतयाहं तयोदितः अहं लङ्कापुरीवीर निर्जिता विक्रमेण ते यस्मात् तस्माद् विजेतासि सर्वरक्षांस्य शेषतः तत्राहं सर्वरात्रं तु विचिन्वञ्जनकात्मजां रावणान्तः पुरगतो न चापश्यं सुमध्यमां ततः सीतामपश्यंस्तु रावणस्य निवेशने शोकसागरमासाद्य न पारमुपलक्षये शोचता च मया दृष्टं प्राकारेण समावृतं काञ्चनेन विकृष्टेन गृहोपवनमुत्तमं सप्राकारमवप्लुत्य पश्यामि बहुपादपम् अशोकवनिका मध्ये शिंशपापादपो महान् तमारुह्य च पश्यामि काञ्चनं कदलीवनम् अदूरे शिंशपावृक्षात् पश्यामि वरवर्णिनीं श्यामां कमलपत्राक्षीम् उपवासकृशाननां तदेकवासः संवीतां रजोध्वस्तशिरोरुहां शोकसन्तापदीनाङ्गीं सीतां भर्तृहिते स्थितां राक्षसीभिर्विरूपाभिः क्रूराभिरभिसंवृतां मांसशोणितभक्षाभिर्व्याघ्रीभिर्हरिणीमिव सा मया राक्षसी मध्ये तर्ज्यमाना मुहुर्मुहुः एकवेणीधरादीना भर्तृचिन्तापरायणा भूमिशय्या विवर्णाङ्गी पद्मिनीव हिमागमे रावणाद्विनिवृत्तार्थामर्तव्यकृतनिश्चया कथञ्चिन्मृगशाभाक्षी तूर्णमासादिता मया तां दृष्ट्वा तादृशीं नारीं रामपत्नीं यशस्विनीं तत्रैव शिंशपावृक्षे पश्यन्नहमवस्थितः ततो हलहलाशब्दं काञ्चीनूपुरमिश्रितं शृणोम्यधिकगम्भीरं रावणस्य निवेशने ततोऽहं परमोद्विग्नः स्वरूपं प्रतिसंहरन् अहं तु शिंशपावृक्षे पक्षीवगहने स्थितः ततो रावणदाराश्च रावणश्च महाबलः तं देशं समनुप्राप्ता यत्र सीता भवत्स्थिता
तद्दृष्ट्वाथ वरारोहा सीता रक्षो गणेश्वरं सङ्कुच्योरुस्तनौ पीनौ बाहुभ्यां परिरभ्य च वित्रस्तां परमोद्विग्नां वीक्षमाणां ततस्ततः त्राणं किञ्चिदपश्यन्तीं वेपमानां तपस्विनीं तामुवाच दशग्रीवः सीतां परमदुःखिताम् अवाक्षिराः प्रपतितो बहुमन्यस्वभामिनि यदि चेत्त्वं तु दर्पान् मां नाभिनन्दसि गर्विते द्वौ मासावन्तरं सीते पास्यामि रुधिरं तव एतत् श्रुत्वा वचस्तस्य रावणस्य दुरात्मनः उवाच परमक्रुद्धा सीता वचनमुत्तमं राक्षसाधमरामस्य भार्याममिततेजसः इक्ष्वाकुकुलनाथस्य स्नुषां दशरथस्य च अवाच्यं वदतो जिह्वा कथं न पतिता तव किं स्विद्वीर्यं तवानार्य यो मां भर्तुरसन्निधौ अपहृत्यागतः पाप तेनादृष्टो महात्मना न त्वं रामस्य सदृशो दास्येऽप्यस्य न युज्यसे अजेयः सत्यवादी च रणश्लाघी च राघवः जानक्यापरुषं वाक्यम् एवमुक्तो दशाननः जज्वालसहसा कोपाच्चितास्थ इव पावकः विवृत्य नयने क्रूरे मुष्टिमुद्यम्य दक्षिणं मैथिलीं हन्तुमारब्धः स्त्रीभिर्हाहाकृतं तदा स्त्रीणां मध्यात् समुत्पत्य तस्य भार्या दुरात्मनः वरामन्दोदरी नाम तया स प्रतिषेधितः उक्तश्च मधुरां वाणीं तया समदनार्दितः सीतया तव किं कार्यं महेन्द्रसमविक्रम देवगन्धर्वकन्याभिर्यक्षकन्याभिरेव च सार्धं प्रभो रमस्वेह सीतया किं करिष्यसि ततस्ताभिः समेताभिर्नारीभिः स महाबलः प्रसाद्य सहसा नीतो भवनं स्वं निशाचरः याते तस्मिन् दशग्रीवे राक्षस्यो विकृताननाः सीतां निर्भत्सयामासुः वाक्यैः क्रूरैः सुदारुणैः तृणवद्भाषितं तासां गणयामास जानकी तर्जितं च तदा तासां सीतां प्राप्य निरर्थकं वृथा गर्जितनिश्चेष्टा राक्षस्यः पिशिताशनाः रावणाय शशंसुस्ताः सीता व्यवसितं महत् ततस्ताः सहिताः सर्वा विहताशा निरुद्यमाः परिक्षिप्य समन्तात्तां निद्रावशमुपागताः तासु चैव प्रसुप्तासु सीता भर्तृहिते रता विलप्य करुणं दीना प्रशुशोच सुदुःखिता तासां मध्यात् समुत्थाय त्रिजटावाक्यमब्रवीत् आत्मानं खादत क्षिप्रं न सीता विनशिष्यति जनकस्यात्मजा साध्वी स्नुषा दशरथस्य च स्वप्नो ह्यद्य मया दृष्टो दारुणो रोमहर्षणः रक्षसां च विनाशाय भर्तुरस्या जयाय च अलमस्मान् परित्रातुं राघवाद् राक्षसीगणम् अभियाचाम वैदेहीमेतद्धि मम रोचते यस्याह्येवं विधस्वप्नो दुःखितायाः प्रदृश्यते सा दुःखैर्विविधैर्मुक्ता सुखमाप्नोत्यनुत्तमं प्रणिपातप्रसन्ना हि मैथिली जनकात्मजा अलमेषा परित्रातुं राक्षस्यो महतो भयात् ततः सा ह्रीमती बाला भर्तुर्विजयहर्षिता अवोचद्यदि तत्तथ्यं भवेयं शरणं हि वः तां चाहं तादृशीं दृष्ट्वा सीताया दारुणां दशां चिन्तयामास विक्रान्तो न च मे निर्वृतं मनः सम्भाषणार्थं च मया जानक्याश्चिन्तितो विधिः इक्ष्वाकूणां हि वंशस्तु ततो मम पुरस्कृतः श्रुत्वा तु गदितां वाचं राजर्षिगणपूजितां प्रत्यभाषत मां देवी बाष्पैः पिहितलोचना कस्त्वं केन कथं चेह प्राप्तो वानरपुङ्गव का च रामेण ते प्रीतिः तन्मे शंसितुमर्हसि तस्यास्तद्वचनं श्रुत्वा यहमपि अब्रवं वचः देवि रामस्य भर्तुस्ते सहायो भीमविक्रमः सुग्रीवो नाम विक्रान्तो वानरेन्द्रो महाबलः
तस्य मां विद्धि भृत्यं त्वं हनुमन्तमिहागतं भर्त्राहं प्रेषितस्तुभ्यं रामेणाक्लिष्टकर्मणा इदं च पुरुषव्याघ्रः श्रीमान् दाशरथि स्वयम् अङ्गुलीयमभिज्ञानम् अदात्तुभ्यं यशस्विनी तदिच्छामि त्वया ज्ञप्तं देवी किं करवाण्यहं रामलक्ष्मणयोः पार्श्वं नयामि त्वां किमुत्तरम् एतच्छ्रुत्वा विदित्वा च सीता जनकनन्दिनी आह रावणमुत्साद्य राघवो मां नयत्विति प्रणम्य शिरसा देवीम् अहमार्यामनिन्दिताम् राघवस्य मनोक्लादम् अभिज्ञानमयाचिषम् अथ मामब्रवीत् सीता गृह्यतामयमुत्तमः मणिर्येन महाबाहू रामस्त्वां बहुमन्यते इत्युक्त्वा तु वरारोहा मणिप्रवरमद्भुतं प्रायच्छत्परमोद्विग्ना वाचा मां सन्दिदेशः ततस्तस्यै प्रणम्याहं राजपुत्र्यै समाहितः प्रदक्षिणं परिक्रामन्निहाभ्युद्गतमानसः उत्तरं पुनरेवेदं निश्चित्य मनसा तया हनुमन्मम वृत्तान्तं वक्तुमर्हसि राघवे यथा श्रुत्वैव न चिरात् तावुभौ रामलक्ष्मणौ सुग्रीवसहितौ वीरौ उपेयातां तथा कुरु यद्यन्यथा भवेद्येतत् द्वौ मासौ जीवितं मम न मां द्रक्ष्यति काकुत्स्थो म्रिये साहमनाथवत् तच्छ्रुत्वा करुणं वाक्यं क्रोधो मामभ्यवर्तत उत्तरं च मया दृष्टं कार्यशेषमनन्तरं ततो वर्धतमेकायः तदा पर्वतसन्निभः युद्धकाङ्क्षी वनं तच्च विनाशयितुमारभे तद्भग्नं वनषण्डं तु भ्रान्तत्रस्तमृगद्विजं प्रतिबुद्धा निरीक्षन्ते राक्षस्यो विकृताननाः मां च दृष्ट्वा वने तस्मिन् समागम्य ततस्ततः ताः समभ्यागताः क्षिप्रं रावणाया च चक्षिरे राजन्वनमिदं दुर्गं तव भग्नं दुरात्मना वानरेण ह्यभिज्ञाय तव वीर्यं महाबल दुर्बुद्धेस्तस्य राजेन्द्र तव विप्रियकारिणः वधमाज्ञापय क्षिप्रं यथासौ विलयं व्रजेत् तच्छ्रुत्वा राक्षसेन्द्रेण विसृष्टा वृषदुर्जयाः राक्षसाः किङ्करा नाम रावणस्य मनोनुगाः तेषामशीतिसाहस्रं शूलमुद्गरपाणिनां मया तस्मिन् वनोद्देशे परिघेण निषूदितं तेषां तु हतशेषाये ते गत्वा लघुविक्रमाः निहतं च महत्सैन्यं रावणाया च चक्षिरे ततो मे बुद्धिरुत्पन्ना चैत्यप्रासादमाक्रमं तत्रस्थान् राक्षसान् हत्वा 100 स्तम्भेन वै पुनः ललामभूतो लङ्कायाः स च विध्वंसितो मया ततः प्रहस्तस्य सुतं जम्बुमालिनमादिशत् राक्षसैर्बहुभिः सार्धं घोररूपैर्भयानकैः तमहं बलसम्पन्नं राक्षसं रणकोविदं परिघेणातिघोरेण सूदयामि सहानुगं तच्छ्रुत्वा राक्षसेन्द्रस्तु मन्त्रिपुत्रान् महाबलान् पदातिबलसम्पन्नान् प्रेषयामास रावणः परिघेणैव तान् सर्वान् नयामि यमसादनं मन्त्रिपुत्रान् हतान् श्रुत्वा समरे लघुविक्रमान् पञ्चसेनाग्रकान् शूरान् प्रेषयामास रावणः तानहं सह सैन्यान् वै सर्वानेवाभ्यसूदयं ततः पुनर्दशग्रीवः पुत्रमक्षं महाबलं बहुभिराक्षसैः सार्धं प्रेषयामास रावणः तं तु मन्दोदरीपुत्रं कुमारं रणपण्डितं सहसाखं समुत्क्रान्तं पादयोश्च गृहीतवान् तमासीनं शतगुणं भ्रामयित्वा व्यपेशयं तमक्षमागतं भग्नं निशम्य सदशाननः तत इन्द्रजितं नाम द्वितीयं रावणः सुतं व्याधिदेशसु संक्रुद्धो बलिनं युद्धदुर्मदं तच्चाप्यहं बलं सर्वं तं च राक्षसपुङ्गवं नष्टौजसं रणे कृत्वा परं हर्षमुपागमं महता हि महाबाहुः
प्रत्ययेन महाबलः प्रेषितो रावणेनैव सह वीरैर्मदोत्कटैः सोऽविषह्यं हि मां बुद्ध्वा स्वसैन्यं चावमर्दितं ब्राह्मेणास्त्रेण स तु मां प्राबध्नाच्चातिवेगितः रज्जुभिश्चाभिबध्नन्ति ततो मां तत्र राक्षसाः रावणस्य समीपं च गृहीत्वा मामुपानयन् दृष्ट्वा सम्भाषितश्चाहं रावणेन दुरात्मना पृष्टश्च लङ्कागमनं राक्षसानां च तं वधं तत्सर्वं च मया तत्र सीतार्थमिति जल्पितं तस्यास्तु दर्शनाकाङ्क्षी प्राप्तस्त्वद्भवनं विभो मारुतस्यौरसः पुत्रो वानरो हनुमानहं रामदूतं च मां विद्धि सुग्रीवसचिवं कपिं सोऽहं दौत्येन रामस्य त्वत्सकाशमिहागतः सुग्रीवश्च महातेजाः स त्वां कुशलमब्रवीत् धर्मार्थकामसहितं हितं पथ्यमुवाच च वसतो ऋष्यमूके मे पर्वते विपुलद्रुमे राघवो रणविक्रान्तो मित्रत्वं समुपागतः तेन मे कथितं राजन् भार्या मे रक्षसा हृता तत्र साहाय्यमस्माकं कार्यं सर्वात्मना त्वया मया च कथितं तस्मै वालिनश्च वधं प्रति तत्र साहाय्यहेतोर्मे समयं कर्तुमर्हसि वालिना हृतराज्येन सुग्रीवेण सह प्रभुः चक्रेऽग्निसाक्षिकं सख्यं रावणः सह लक्ष्मणः तेन वालिनमुत्पाट्य शरेणैकेन संयुगे वानराणां महाराजः कृतः स प्लवतां प्रभुः तस्य साहाय्यमस्माभिः कार्यं सर्वात्मना त्विह तेन प्रस्थापितस्तुभ्यं समीपमिह धर्मतः क्षिप्रमानीयतां सीता दीयतां राघवाय च यावन्न हरयो वीरा विधमन्ति बलं तव वानराणां प्रभावो हि न केन विदितः पुरा देवतानां सकाशं च ये गच्छन्ति निमन्त्रिताः इति वानरराजस्त्वामाहेत्यभिहितो मया मामैक्षत ततः क्रुद्धः चक्षुषा प्रदहन्निव तेन वद्योऽहमाज्ञप्तो रक्षसा रौद्रकर्मणा मत्प्रभावमविज्ञाय रावणेन दुरात्मना ततो विभीषणो नाम तस्य भ्राता महामतिः तेन राक्षसराजोऽसौ याचितो मम कारणात् नैवं राक्षसशार्दूल त्यज्यतामेष निश्चयः राजशास्त्रव्यपेतो हि मार्गः संसेव्यते त्वया दूतवध्यानदृष्टा हि राजशास्त्रेषु राक्षस दूतेन वेदितव्यं च यथार्थं हितवादिना सुमहत्यपराधेऽपि दूतस्यातुलविक्रम विरूपकरणं दृष्टं न वधोऽस्तिह शास्त्रतः विभीषणेनैव मुक्तो रावणः सन्दिदेशतान् राक्षसानेतदेवास्य लाङ्गूलं दह्यतामिति ततस्तस्य वचः श्रुत्वा मम पुच्छं समन्ततः वेष्टितं शणबल्कैश्च जीर्णैः कार्पासजैः पटैः राक्षसाः सिद्धसन्नाहास्ततस्ते चण्डविक्रमाः तदा दहन्त मे पुच्छं निघ्नन्तः काष्ठमुष्टिभिः बद्धस्य बहुभिः पाशैः यन्त्रितस्य च राक्षसैः न मे पीडा भवेत् काचिद् दिदृक्षोर्नगरीं दिवा ततस्ते राक्षसाः शूरा बद्धं मामग्निसंवृतम् अघोषयन् राजमार्गे नगरद्वारमागताः ततोऽहं सुमहद्रूपं संक्षिप्य पुनरात्मनः विमोचयित्वा तं बन्धं प्रकृतिस्थः स्थितः पुनः आयसं परिघं गृह्य तानि रक्षांस्य सूदयम् ततस्तन्नगरद्वारं वेगेनाप्लुतवानहं पुच्छेन च प्रदीप्तेन तां पुरीं साट्टगोपुरां दहाम्यहमसम्भ्रान्तो युगान्ताग्निरिव प्रजाः विनष्टा जानकी व्यक्तं न ह्यदग्धः प्रदृश्यते लङ्कायां कश्चिदुद्देशः सर्वा भस्मीकृता पुरी दहता च मया लङ्कां दग्धा सीता न संशयः
रामस्य हि महत्कार्यं मयेदं विदधीकृतम् इति शोकसमाविष्टः चिन्तामहमुपागतः अताहं वाचमश्रौषं चारणानां शुभाक्षरां जानकी न च दग्धेति विस्मयोदन्तभाषिणां ततो मे बुद्धिरुत्पन्ना श्रुत्वा तामद्भुतां गिरम् अदग्धा जानकीत्येव निमित्तैश्चोपलक्षिता दीप्यमाने तुलाङ्गूले न मां दहति पावकः हृदयं च प्रहृष्टं मे वातासुरभिगन्धिनः तैर्निमित्तैश्च दृष्टार्थैः कारणैश्च महागुणैः ऋषिवाक्यैश्च सिद्धार्थैः अभवं हृष्टमानसः पुनर्दृष्ट्वा च वैदेहीं विसृष्टश्च तया पुनः ततः पर्वतमासाद्य तत्रारिष्टमहं पुनः प्रतिप्लवनमारेभे युष्मद्दर्शनकाङ्क्षया ततः पवनचन्द्रार्कसिद्धगन्धर्वसेवितं पन्थानमहमाक्रम्य भवतो दृष्टवानिह राघवस्य प्रभावेण भवतां चैव तेजसा सुग्रीवस्य च कार्यार्थं मया सर्वमनुष्ठितम् एतत् सर्वं मया तत्र यथावदुपपादितम् अत्र यन्न कृतं शेषं तत्सर्वं क्रियतामिति इत्यार्षे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये श्रीमत्सुन्दरकाण्डे 58 सर्गः।